वास्तव्याय नमो वास्तव्याय च वास्तुवाय च ओम नमः सोमाय च रुद्राय नमः साम्राय च अरुणाय नमः सिंहाय च पशुपतये नमो नीलग्रीवाय च चित्तकण्ठाय नमः कपर्दिने च युक्तकेशाय नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विष्टाय नमो मेघष्टमाय देशपदे च नमो रस्वाय च वामनाय च नमो बृहदे च मत्स्ये च नमो वृद्धाय च समृद्धने च नमो अग्रयाय च प्रथमाय नमः आशवे च दिगाय च नमः शीघ्रियाय च सेभ्याय नमः ऊर्ध्याय च वस्पन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पकल्भाय च नमो निगन्याय च बुद्धियाय च नमः सौभ्याय च पृथ्व्याय च नमो याम्याय च क्षेम्याय च नमः उर्वऱ्याय च कल्याय च नमः स्रोत्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिष्ठवाय च नमः आश्विनाय